श्री परशुरामाष्टकम् आचार्य राधेश्याम अवस्थी रसेन्दुकृतम्। श्रीमद्भगवत्परशुरामाय नमः। विप्रवंशावतंशं सदा नौम्यहं रेणुकानन्दनं जामदग्ने प्रभो द्रोहक्रोधाग्निवैकष्टतां लोपकं रेणुकानन्दनं वन्दते सर्वदा। क्षत्रदुष्टान्तकं वैकरस्यं धनुं राजते यस्य हस्ते कुठारं प्रभो फुल्लरक्ताब्जनेत्रं सदा भास्वरं रेणुकानन्दनं वन्दते सर्वदा। तेजसं शुभ्रदेहं विशालौकरौ श्वेतयज्ञोपवीतं सदा धारकं दिव्यभाले त्रिपुण्ड्रं जटाजूवरं रेणुकानन्दनं वन्दते सर्वदा। भक्तपालं कृपालं कृपासागरं रौद्ररूपं करालं सुरैः वन्दितैः जन्मतो ब्रह्मचारी व्रतिधारकः रेणुकानन्दनं वन्दते सर्वदा। ज्ञानविज्ञानशक्तिश्च भण्डारकः वेदयुद्धेषु विद्यासु पारङ्गतः वासमाहेन्द्रशैले शिवाराधकः रेणुकानन्दनं वन्दते सर्वदा। ज्ञानदाता विधाता सदा भूतले पापसन्तापकष्टादिसंहारकः दिव्यभव्यात्मकं पूर्णं योगीश्वरं रेणुकानन्दनं वन्दते सर्वदा। आर्तदुःखादिकानां सदा रक्षकः भीतदैत्यादिकानां सदा नाशकः त्रिणगुणः सप्त कृत्वा तु भूर्दत्तकः रेणुकानन्दनं वन्दते सर्वदा। शीलकारुण्यरूपं दयासागरं भक्तिदं कीर्तिदं शान्तिदं मोक्षदं विश्वमायापरं भक्तसंरक्षकं रेणुकानन्दनं वन्दते सर्वदा। भार्गवस्याष्टकं नित्यं प्रातः सायं पठेन्नरः तस्य सर्वभयं नास्ति भार्गवस्य प्रसादतः इति आचार्य राधेश्यामावस्थी रसेन्दुकृतं श्रीपरशुरामाष्टकं सम्पूर्णम्।